नंद स्वामी महाराज ने जय श्री लक्ष्मीनारायण देवने श्री गोपीनाथ महाराज ने श्री कष्टभंजन देवने राजा गास्त्रबोधे राजाधिराज रघुनायक न्दूरचर्चितकलेवरनेष्टिकेरा श्रीरामदूतहनुमत् धरसङ्कटं मे सीतानि मेतजरभूतमभूरिकाष्ट प्रोत्साहे कसहायः शास्रबोध पतिघाटकराजधाने श्रीरामदुदहनुमत् हर सङ्कटं मे दुर्वार्य रावणविसर्जितशक्तिघात कण्ठा सुलक्ष्मणसुखायत जीवल्ये त्रोणाचलानयनन्दितरा हर श्रीरामदोतहनुमहरसङ्कटं मे रामागमो वितरितारितबन्ध्वयोगुहाभिमानभरतार्वितपारिपर रामाद्रिपद्मधुबी भवदनन्तरा दीया मार्याञ्जने पुरतप फलपुत्र भाव तारक्षूर्बमोचितव पूर्वलती प्रवेग श्री हनुमत भरसंकट उम्मे नाना सवीर क्रत्या रावणारुणसमीक्षणतोप्रदर्श रोरघ्नसा सु तदपि तदमन्त्रजाप श्रीरामदोदहनुमतहरसङ्कटं मे यन्नामधेयपदकश्रुतिमात्रतोऽपि ब्रह्मराक्षस पिशा जगणाश्च भूता पे मारिकाश्च सभयं ह्यपयाति हनुमत श्रीरामदोतः मतहरसङ्कटं मे त्वं भक्तमानस समीक्षितपूर्तिशक्तो ीनस्य दुर्मदसपर्णभयाति भाज ईष्टं ममामि परिपूरय पूर्णकाम श्रीरामदूतहनुमतहरसङ्कटं मे श्री हर सङ्कटम् बोली श्री कृष्ण भारत पूजा